सुप्रभातम् इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमयस्मृतिरङ्गभाजाम् प्रज्ञां परार्थसुलभां परमां प्रसूते इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमयस्मृतिरङ्गभाजाम् प्रज्ञां परार्थसुलभां परमां प्रसूते कमलाकुचूचुककुङ्कुमतो नियतारुणतातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते कमलाकुचूचुककुङ्कुमतो नियतारुणतातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरणागतवत्सल सारनिधे परिपालय मां वृषशैलपते अतिवेलतया तव दुर्विषहै अनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमते जनताभिमताधिकदानरतात् परदेवतया गदितान्न गमै कमलादयितान्न परं कलये करवेणुरवा